Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold that breath. Oh. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणि विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ते सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गम् सीता समारोपितवामभागम् पाणौ महासायकचारुचापम् नमामि रामं रघुवंशनाथम् लालदेहलालीलसे अरुधरि लाल लङ्गूर वज्रदेह दानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोष्पदीकृतवाराशिं मशिकीकृतराक्षसम् रामायण महामाला रत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयम् अनघम् निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशम् वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम् नान्या स्पृहा रघुपते हृदये स्मदीये
सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarkandam session from Valmiki Ramayana. We are doing the first chapter, Prathama Sarga, and we have finished 130 verses last week. And now we intend to complete the chapter, so let's hold on the stamina on the long haul, and we'll complete it with his bala. It's his might, his glories. So he will definitely grant us strength to withstand this, and then continue the Parayan till our next session comes. So sometimes you might not be able to do the full chapter. Do 50 verses today, 50 verses tomorrow, spend some 10 minutes, and somehow keep doing it so that the verses remain on tip of the tongue. So let's complete. And in next 2-3 days, I should post the whole Parayan chapter chanting before I leave all the time. So without wasting our time, those who want to volunteer, please raise your hands. Lots of verses to cover, so lots of chanting as well. Lots of hands are welcome. Okay. Lakati will start first with you. Number 131. त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा. न and stha. Na is alpa, sorry, Hasvaswara, stha is a conjunct. So na sthatavyam, tha is alpaswara, vya is a conjunct, tavya should happen. But stha, though it is, no, not for stha, sorry. No, there is no other thing. Yeah. So nastatavyamihantara. Okay. So we'll continue like last week. We'll keep on chanting. And when you have a doubt, you can stop the chanting anytime, unmute and ask the question. And if there is something different or special or little tougher ones, I will stop over there to again explain the rule. But by now, I think all the rules are thorough. And again, I don't see any totally newcomers to chanting in the group. All are familiar. Okay. So we will try to maintain the speed. But it's not that I'm in a hurry. Those who need it slower can please stop me anytime and make the speed slow or ask doubts. We can discuss that verse and go. The pronunciation. Let's go. त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव.
इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिः हा पूजितश्चोपपन्नाभिराशीर्भिर्ह sorry पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः सपर्वतः समुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः अथोर्ध्वन्दूरमागत्य हित्वा शैलमहार्णवौ अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे ऊर्ध्वन्दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेऽम्बरे भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः. So that Hrasva Dirgha, we have to be aware. Yes, that Bhu was Dirgha. Then that tune will fit. Bhuyashcho. Then in that second line, Vayu, U is small, but Su is Dirgha, Nu is small. Vayu sooner. So when we do that, then only the tune will come. Nira, the tune. Bo, dirgha. So whenever the dirgha sounds come, if we hold them, then the tune will fit easily. Bhuyaschordhvam gatim prapya girintama. So girin, that was short. We spend less time over there. Then Vayu sooner nira. See, so nurni was shorter sound. Ra is a longer sound. Su is longer sound. So we spend more time on the longer sounds. Vayu niralambo jagama kapikunjara. Kapikunjara, all are Hrasva sounds. So kapikunjara has happened fast. But jagama, on the gama, we have kept a little longer time. So always remember, dirgha sounds will get more time, then the tune will fit. And if we give dvitva pressures, then that sound of that mantra will be powerful. So these 2 points we should keep. Where to spend more time, and when the dvitva comes, how to give a pressure on that alphabet. So that's the only crux of the chanting. And of course, the Mahapranas, the ba, bha, that should not miss. Okay, let's go. Number 136. तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् प्रशशंसुसुराः सर्वे सिद्धाश्च परमर्षयः प्रशशंसुसुराः सर्वे सिद्धाश्च परमर्षयः तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् प्रशशंसुसुराः सर्वे सिद्धाश्च परमर्षयः
Dvitiya, the dvi short T long. Hanumato drishtva. Even that half sh we have to say murdhani shakara. So dushkaram, that half sh murdhani shakara. Prasha shaun sus visarga sakara. Prasha shaun su. So first two are shakaras. The next one is sakara. So sometimes when too many sh and sas are alternating, one of the sa will also become sh. So we have to like deliberately put attention and say prashashamsu. And visarga sa, then prashashamsu suras sarve. Again visarga sa. So a lot of sakaras and shakaras are alternating over there. We have to be little mindful. And of course, siddha, the dha mahaprana has to sound, not siddha, siddha, and paramar praya. That again, murdhani shakara sound has to come. तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रशशंसुः सर्वे सिद्धाश्च परमर्षयः स श प्र. When they alternate, if we chant it correctly, the sound is very nice. So we should be like, especially when those, now we got sura sarve, so both the visargas have become sakara. But sometimes one of it will be a shakara. Then to distinct that the pronunciation should be distinct of sh and a s. Then those sounds are very nice to them. Okay, let's go. 137. देवताश्च भवन् हृष्टास्तत्र स्थास्तस्य कर्मणा देवताश्च भवन् हृष्टास्तत्र स्थास्तस्य कर्मणा. So over here it is between the th and the th alternating. That's right. काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः. देवताश्च भवन् हृष्टास्तत्र स्थास्तस्य कर्मणा. काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः. Very good. Yes, the shakaras, sakaras, tha and tha. That's what I said, Mahaprana and all. We have to just be very precise. We can go slow if you all want. You can pause me anytime if it is getting faster. देवताश्च भवन् हृष्टास्तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः. 138. उवाच वचनं धीमान् परितोषात् स गद्गदम्. उवाच वचनं धीमान् परितोषात् स गद्गदम्. सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः. सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः. उवाच वचनं धीमान् परितोषात् स गद्गदम्. सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः. उवाच वचनं धीमान् परितोषात् स गद्गदम्. सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः. हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम्. हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम्. अभयन्ते प्रयच्छामि गच्छ सौम्य यथा सुखम्. अभयन्ते प्रयच्छामि गच्छ सौम्य यथा सुखम्. हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम्. अभयन्ते प्रयच्छामि गच्छ सौम्य यथा सुखम्. हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम्. अभयन्ते प्रयच्छामि गच्छ सौम्य यथा सुखम्. Last one for you, Lataji. साह्यं कृतं ते सुमहद्विश्रान्तस्य हनूमतः. साह्यं कृतं ते सुमहद्विश्रान्तस्य हनूमतः. क्रमतो योजनशतं निर्भयस्य भये सति. क्रमतो योजनशतं निर्भयस्य भये सति. साह्यं कृतं
साह्यन् कृतन्ते सुमहद्विश्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति. Thank you, Lataji. When one round finishes, probably on the second round, I'll call you again. Thank you. साह्यं कृतन्ते सुमहद्विश्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति योजन. If we do that, then only the tune will fit. Yo dirgha, we have to hold. Kramato yojanashatam because after that janashatam nirbhayasya, everything is going in a hrasva sound. So hold that yo, then all the hrasvas would fit in that. And in that only bhaye is coming, ye is only getting dirgha sound. Okay, Nikhilaji. Next 10 verses, 141 to 150. रामस्यैष हितायैव याति दाशरथेः कपि. रामस्यैष हितायैव याति दाशरथेः कपिः. दाशरथेः कपिः. रामस्यैष हितायैव याति दाशरथेः कपिः. सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया. सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया. रामस्यैष हितायैव याति दाशरथेः कपिः. सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया. रामस्यैष हितायैव याति दाशरथेः कपिः. सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया. सतत्प्रहर्षमलभद्विपुलं पर्वतोत्तमः. सतत्प्रहर्षमलभद्विपुलं पर्वतोत्तमः. देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम्. देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम्. सतत्प्रहर्षमलभद्विपुलं पर्वतोत्तमः. देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम्. सतत्प्रहर्षमलभद्विपुलं पर्वतोत्तमः. देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम्. शतक्रतु क्र, that is द्वित्वा. स वै दत्तवरः शैलो बभूवावस्थितस्तदा. स वै दत्तवरः शैलो बभूवावस्थितस्तदा. हनूमांशमुहूर्तेन व्यतिचक्राम सागरम्. हनूमांशमुहूर्तेन व्यतिचक्रम सागरम्. क्राम किमात्रा. हनूमांशमुहूर्तेन व्यतिचक्राम सागरम्. स वै दत्तवरः शैलो बभूवावस्थितस्तदा. हनूमांशमुहूर्तेन व्यतिचक्राम सागरम्. We have to hold the who. स वै दत्तवरः शैलो बभूवा. That one. मुहूर्तेन सु. हनूमांश्च व्यतिचक्राम सागरम्. Correct. So babhuva, that is also dirgha bhu. Muhurtena, mu is short and hu is long. So if we miss that hu, if we make that hu short, then the tune will feel little short. Savai dattavara shailo babhuvavasthitastada hanumamsha muhurtena vyatichakrama sagaram. Muhurtena vyatichakrama. Navya is a dvitva. I don't think I chanted in the first go. Okay. Tato devas gandharva siddhascha paramarshayah. ततो देवास गन्धर्वा सिद्धाश्च परमर्षयः. अब्रुवन् सूर्यसङ्काशां सुरसान्नागमातरम्. अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम्. The sun Nagamatar.
अब्रुवन् सूर्यसङ्काशांसु सुरसान्नागमातरम् ततो देवास गन्धर्वा सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशांसुरसान्नागमातरम् Surya Sankasham Surasam Nagamataram. So Surya Sang, that first Sa's Anuswara is Ngakara. Asha, that Sha's Anuswara is Makara. Surasa, that Sa's Anuswara is Nakara. Tato devas gandharva siddhascha paramarshayah abruvan, that is a dvitva, abruvan. Abruvan surya sankasham surasannagamataram ayam vatatmaja shriman plavate sagaropari अयं वातात्मज श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर अयं वातात्मज श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचर Correct. Ayam vatatmaja Shriman plavate sagaropari Hanuman nama tasyatvam. Tasyatvam, that's ta will have a pressure, but sir is having a best. Tasyatvam. So because tvam is a dvitva. Where did I lose it? Hanuman nama tasyatvam muhurtam vignamachara Rakshasam रूपमास्थाय सुघोरं पर्वतोपमम् राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता एवमुक्त्वा तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः एवमुक्त्वा तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः Samudra madhye so both will be both mas are dvitva sounds. Say that last line again. समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः Correct. एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहम् विकृतं च विरूपं च सर्वस्य च भयावहम् In Virupa, that Ru is a Dirgha. Everybody must have noticed both of us have chanted Ru Dirgha.
प्लवमानौ हनूमन्तमावृत्येदमुवाचः प्लवमानं हनूमन्तमावृत्येदमुवाचः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तमावृत्येदमुवाचः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानौ हनूमन्तमावृत्येदमुवाचः मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानरर्षभ मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानर मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् अहं त्वां भक्षयिष्यामि प्रविशेदं ममानम् here there is dvitva here right first भक्षयिष्यामि प्रविशेदं Correct. Yes, yeah. अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् मम भक्ष्यः प्रदिष्टस्त्वामीश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् Thank you, Nikhilji. We'll call again in the next round when we have verses. मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननम् Radha Krishnan ji for next 10 verses 151 to 160 वर एष पुरा दत्तो मम धात्रेति सत्वरा वर एष पुरा दत्तो मम दात्रेदि सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः व्यादाय वक्त्रं विपुलं स्थिता मारुतेः पुरः स्थिता सा मारुते सा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः वर एष पुरा दत्तो मम धात्रेदि सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः Correct. वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् एवमुक्तः सुरसया प्रहृष्टवदनोऽब्रवीत् वदनो ब्रवीत् रामो दाशरथेर्नाम प्रविष्टो दण्डकावनम् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् नाम प्रविष्टो द्वित्वा रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया लक्ष्मणेन सह भ्रात्रा वैदेह्या चाभिभार्यया एवमुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्राता वैदेह्या चाभिभार्यया You have भ्राता और भ्रात्रा भ्रात्रा okay. लक्ष्मणेन सह भ्रात्रा वैदेह्या चाभिभार्यया एवमुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् रामो दाशरथेर्नाम प्रविष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा सह भ्रात्रा इज अ द्वित्वा लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया 153
अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्य सीता हृदा भार्या रावणेन यशस्विनी अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृदा भार्या रावणेन यशस्विनी अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् After that is Athavamai. अथवा Athavamai. Maithili I have as 155. Tasya Sakasham I has 154. Yeah, You have what? I have after Karyavishattasya Athava Maithilim Drishtva Ramam Ramam Chaklishta. So that is at 155. Then what you 55. have after that? Eva Mukta Hanumata Surasa Kamarupini. That is 156. So 154 you don't have. Tasya Sakasham Dutoham Gamishye Ramashasana. No. 154. It's not there in mine. No. I think they Okay. omitted that. Yeah. Okay, So I'll just chant that. You can only repeat because you won't be able to reproduce it. So 154 is Tasya Sakashan Dutoham Tasya Sakashan Dutoham Gamishye Ramashasanat. Samishye Rajasa Shasanat Rama. Kartumarhasi Ramasya Kartumarhasi Ramasya. Sahyam Vishayavasini. Sorry, Sahyam? Vishayavasini. Sahyam Vishaya Vasini. Okay, so I'll just chant that much and then we'll go to Athava. Rashmi, sorry to interrupt. This is 154 you chanted. Yes. But in the Gita press it is Anya Karya Vishaktasya. We finished Yeah. that just now. He Then the chanted next that. line is Tasya Sita, isn't it? So Sita, instead of Sita, Tasya Sita is the second line. That also we finished. That That is he chanted. That is 153. Yeah. Oh, 154, there is no, even in my book, it's not there. I'm surprised. But the English, yeah. The number is there, but that verse is not there. So I'll just chant of that and then we will go to 155, which is your 154. Tasya sakashan dutoham gamishye Ramashasanat kartumarhasi Ramasya sahyam vishayavasini. This is as 154. I'll post that in the group separately later. 155, which is your 154 now. Athava maithilin drishtva raman chaklishta Athava Maithilim Drishtva Raman Chaklishtakaarinam आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते Agamishyami te Bhaktram Satyam Pradishrinomi te Athava Maithilim Drishtva Raman Chaklishtakaarinam Agamishyami te Bhaktram Satyam Pradishrinomi te अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेशवरो मम अब्रवीन्नादिवर्तेन् मां कश्चिदेश वरो मम
एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नादिवर्तेन्मां कश्चिदेष वरो मम एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेष वरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् फलं जिज्ञासमाना सा नागमाता हनूमतः बलं जिज्ञासमाना सा नागमाता हनूमतः तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनूमतः तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनूमतः निविश्य वदनं मेद्य गन्तव्यं वानरोत्तम निविश्य वदनं मेद्य गन्धव्यं वानरोत्तम वर एष पुरा दत्तो मम धात्रेति सत्वरा वर एष पुरा दत्तो मम दात्रेदि सत्वरा निविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वर एष पुरा दत्तो मम दात्रेदि सत्वरा विविश्य वदनं मेद्य गन्तव्यं वानरोत्तम वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः व्यादाया विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसि अब्रवीत् कुरु वै वक्त्रय्येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् अब्रवीत् कुरु वै वक्त्रय्येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् अब्रवीत् कुरु वै वक्त्रं येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायताम् Thank you, Radha Krishnan. Pushpaji. (161 to 170) दशयोजन विस्तारो हनूमान् भवत्तदा दशयोजन विस्तारो. There is babhuva hanumanstada. Is it correct? Okay. You can, yeah, you can, yes, you can read in the book, yeah. दशयोजन विस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतम् तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतम् There is one more line for 161. चकार सुरसाप्यास्यं विंशद्योजनमायतम् चकार सुरसा. Sorry, Varshaji. Chakara surasa. Pyasyam. You have that line? There is Vaktram here.
Okay. So Asyam Vaktram both are okay. Vyumshad Yojanam Ayatam. What is in your book? You can read. चकार सुरसा वक्त्रं चत्वारिंशत्थायतम्. Sorry, I didn't read properly. Chatvarimshat. No, it's not Chatvarimshat. Chatvarimshat will come later. Surasapyasyam Vyumshad Yojanam Ayatam. So, there are 3 lines for 161. Dashayojana Vistaro Hanuman Bhavattada. Then Tandrishtva Megha Sankasham Dashayojana Mayatam. And then Chakara. You want to write it down? It's in the next verse, Varshaji. I got it. Chakara surasa vaktam shashti yojanamayatam. No. Shashti No. No. Shashti, it is all later. Chatvarimshat, Shashti is coming later. Before that, Vimshat is there. So please write the 20th. Trimshad will come, Chatvarimshat, one by one. So now Dasha Yojana, after Dasha, after 10, 20, 30, 40, it will come. So now this is for 20. 20 is Vimshat. Yeah, correct. So Chakara, Surasapyasyam. Chakara surasasyam. Surasapyasyam. Surasapyasyam. Chachasrasasyam. Vyumshat Yojanamayatam. Vimshad yojanamayatam. Okay, read that line again. Last line you read again so that we know if any spelling mistake. Chakara surasapyasam vyojamayatam. Pyasam, no, Pyasyam. Asya. Pyasyam. So, Surasa api Asyam Vimshad Yojana. So, he did 10, she did 10, he did 10, she did 20, he did 20, like that it will, the mouth is widening. So, Chakara Surasa Pyasyam Vimshat Yojana Mayatam. Read that line. Chakara surasapyasyam vimshad yojanamayatam. Okay, all the 3 together. All 3. Yes. Dashayojana vistaro babhuva hanumanstada tandrishtva megha sankashan dashayojanamayam chakara surasapyasyam vimshad yojanamayam. Correct. Dashayojana vistaro hanuman bhavattada tandrishtva megha sankashan dashayojana chakara surasapyasyam vimshat yojana 162. Hanumam stutatah kruddhash trimshad yojana हनुमांस्तु ततः क्रुद्धस्त्रिंशद् योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत् तथोच्छ्रितम्. चकार सुरसा वक्त्रं चत्वारिंशत् तथायतम्. Okay. हनुमांस्तु ततः क्रुद्धस्त्रिंशद् योजनमायतः चकार सुरसा वक्त्रं चत्वारिंशत् तथायतम्. So tathochritam, this uchrita will keep on repeating now for few verses. But we'll see. Hanumamstu tatah kruddhastrimshat yojanamayatah chakara surasa vaktran chatvarimshat tathochritam babhuva hanuman veerah panchashad yojanochritah. Babhuva hanuman veerah panchashad yojanochritah. Chakara surasa vaktram shashti yojanamuchritam. Chakara surasa vaktram shashti yojanam. It's mayatam. Is it okay, Varshaji? Yes. Chakara surasa vaktram shashti yojanamayam. Babhuva hanuman veerah panchashad yojanochritah.
चकारसुरसवक्त्रं षष्टियोजनमायतम् भूव हनुमान् वीरः 50 योजनोच्छ्रितः चकार सुरसावक्त्रं 6 योजनमुच्छ्रितम् तदैव हनुमान् वीरः 70 योजनोच्छ्रितः तथैव हनुमान् वीरः 70 योजनोच्छ्रितः तथैव it should be तदैव okay तथैव here तदैव okay तदैव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसावक्त्रमशीतिं योजनोच्छ्रितम् चकारसुरसावक्त्रम् 80 योजनोच्छ्रितम् तदैव हनुमान् वीरः 70 योजनोच्छ्रितः चकारसुरसावक्त्रम् 80 योजनोच्छ्रितम् तदैव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसावक्त्रमशीतिं योजनोच्छ्रितम् हनुमाननलप्रख्यो 90 योजनोच्छ्रितः हनुमानचलप्रख्यो 90 योजनोच्छ्रितः चकार सुरसावक्त्रं 100 योजनमायतम् चकारसुरसावक्त्रं 100 योजनमायतम् हनुमानचलप्रख्यो 90 योजनोच्छ्रितः चकारसुरसावक्त्रं 100 योजनमायतम् हनुमाननलप्रख्यो 90 योजनोच्छ्रितः चकार सुरसावक्त्रं 100 योजनमायतम् तद्दृष्ट्वा व्यादितन्त्वास्यं वायुपुत्रः स बुद्धिमान् तद्दृष्ट्वा व्याधितन्त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घं जिह्वं सुरसया सुभीमन्नरकोपमम् दीर्घं जिह्वं सुरसया सुभीमन्नरकोपमम् तद्दृष्ट्वा व्याधितन्त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घं जिह्वं सुरसया सुभीमम् or सुघोरम वर्षाजी That's Subhimam. If you say Subhoram, if you have no problem, both will mean same. दीर्घं जिह्वं सुरसया सुभीमन्नरकोपमम् तद्दृष्ट्वा व्यादितन्त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घं जिह्वं सुरसया सुभीमन्नरकोपमम् स संक्षिप्यात्मनः कायं जीमूत इव मारुतिः संक्षिप्त्वात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः तस्मिन् मुहूर्ते हनुमान् Hanuman no is short. Okay. तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः ससंक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः संक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपद्याथ तद्वक्त्रं निष्पत्य च महाबलः सोऽभिपत्याश तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत्
सोऽभिपद्याथ तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये तत्र वैदेही सत्यश्चासीद्वरस्तव गमिष्ये यत्र वैदेही सत्यं चासीद्वरस्तव प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यं चासीद्वरस्तव प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् Shobhaji, next 10 verses 171 to 180 अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानय च वैदेहीं राघवेण महात्मना समानय च वैदेहीं राघवेण महात्मना अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानय च वैदेहीं राघवेण महात्मना अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखम् समानय च वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि प्रशशंस्तुस्तदा हरिम् तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करम् साधु साध्विति भूतानि प्रशशंसुस्तदा हरिम् ससागरमनाधृष्यमभेत्य वरुणालयम् ससागरमनाधृष्यमभ्येत्य वरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः जगामाकाशमाविश्य वेगेन गरुडोपमः ससागरमनाधृष्यमभ्येत्य वरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः ससागरमनाधृष्यमभ्येत्य वरुणालयम् जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरावत चरिते कैशिकाचार्यै
ऐरावत निषेवे चरिते कैशिकाचार्यैरैरावत निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सेविते वारिधाराभिः पतकैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते विमानैः सम्पतिभिश्च विमलैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमस्पर्शैः पावकैरिव शोभिते वज्राशनिसमस्पर्शैः पावकैरिव शोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते वज्राशनिसमस्पर्शैः पावकैरिव शोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते वहता हव्यमत्यन्तं सेविते चित्रभानुना वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते विविक्ते विमले विश्वे विश्वावसुनिषेविते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते विताने जीवलोकस्य वितते ब्रह्मनिर्मिते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते
देवराज गजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीर्यैर्विद्याधरगणैर्वृते बहुशः सेविते वीरैर्विद्याधरगणैर्वृते जगाम वायुमार्गे च गरुत्मानिव मारुतिः जगाम वायुमार्गे च गरुत्मानिव मारुतिः बहुशः सेविते विद्याधरगणैर्वृते जगाम वायुमार्गे च गरुत्मानिव मारुतिः Thank you, Shraddhaji. बहुशः सेविते वीरैर्विद्याधरगणैर्वृते जगाम वायुमार्गे च गरुत्मानिव मारुतिः ललिताजी. Next time 181 to 190. हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा कालागुरुसवर्णानि रक्तपीतसितानि च कालागुरुसवर्णानि रक्तपीतसितानि च Full verse. Okay. हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा कालागुरुसवर्णानि रक्तपीतसितानि च Did you do Dvitva Meghjalani Prakarsan? Did you do Dvitva? Okay, okay. हनुमान् मेघजालानि प्राकर्षन् मारुतो यथा कालागुरुसवर्णानि रक्तपीतसितानि च Correct. Hanuman Meghjalani Prakarsan Maruto Yatha Kala Guru Savarnani Raktapita Sitani Cha Kapina Krishyamanani Mahabhrani Chakashire कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः शन्न will be Dvitva here Pravisannabhra, yeah. Shannabhra nabhra will also be. प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः अपिनाकृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रावृषीन्दुरिवाभाति निष्पतन् शीन्दु प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः भेजेम्बरं निरालम्बं पक्षयुक्त इवाद्रिराट् भेजेम्बरं निरालम्बं पक्षयुक्तम् इवाद्विराट् Sorry? What is the wording? Ivadvirat? Ivadrirat. Ivadrirat.
भेजेम्बरन्निरालम्बं पक्षयुक्त इवाद्रिराट् प्लवमानन्तु तं दृष्ट्वा सिंहिका नाम राक्षसी प्लवमानं तं दृष्ट्वा सिंहिका नाम राक्षसी भेजेम्बरन्निरालम्बं पक्षयुक्त इवाद्रिराट् प्लवमानं तं दृष्ट्वा सिंहिका नाम राक्षसी भेजेम्बरन्निरालम्बं पक्षयुक्त इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं मम महासत्त्वं चिरस्य वशमागतम् इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा च्छायामस्य समाक्षिपत् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतमः पराक्रमः छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे प्रतिलोमेन वातेन महानौरिव सागरे तीर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः कपिः ह्रस्व प्रतिलोमेन वातेन महानौरिव सागरे तीर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कपिः ददर्श स महासत्त्वमुत्थितं लवणाम्भसि ददर्श स महासत्त्वमुत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतेर्विकृताननाम् तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननाम् ददर्श स महासत्त्वमुत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननाम् ददर्श स महासत्त्वमुत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतेर्विकृताननाम् कपिराज्ञा यथाख्यातं सत्त्वमद्भुतदर्शनम् कपिराज्ञा यथाख्यातं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदन्नात्र संशयः छायाग्राहि महावीर्यं तदिदन्नात्र संशयः
तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननां कपिराज्ञा यथा ख्यातं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदन्नात्र संशयः. Thank you, Lalita ma'am. कपिराज्ञा यथा ख्यातं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदन्नात्र संशयः. Gayatri ma'am, next 10 verses 191 to 200. सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः तथां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः व्यवर्तथ महाकाय प्रवृषीव बलाहकः सतं बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्तथ महाकाय प्रवृषीव प्रावृषीव बलाहकः. बुद्ध्वार्थ over there Mahaprana, vyavardhata tadha Mahaprana. Mahaprana has to be strong. Satam, not tam, satam buddhvartha tattvena simhika matiman kapihi vyavardhata mahakaya pravrushiva balahakaha तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालाम्बरसन्निभम् वक्त्रं प्रासारयामास पातालान्तरसन्निभम् पातालान्तरसन्निभम्. Sorry? Okay, go ahead. Sorry. तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रासारयामास पातालान्तरसन्निभम्. तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालाम्बरसन्निभम् फनराजीव गर्जन्ति वानरं समभिद्रवत् गणराजीव गर्जन्ति वानरं समभिद्रवन्त् सददर्श ततस्तस्या विकृतं सुमहन्मुखम् सददर्श ततस्तस्या विवृतं सुमहन्मुखम् गणराजीव गर्जन्ति वानरं समभिद्रवम् सददर्श ततस्या विवृतं सुमहन्मुखम् घनराजीव गर्जन्ति वानरं समभिद्रवत् सददर्श ततस्तस्या विकृतं सुमहन्मुखम् कायमात्रं च मेधावी मर्माणि च महाकपिः कायमात्रं च मेधावी ममार्नि च महाकपिः तस्या विकृते वक्त्रे वज्रसंहननः कपिः तस्या विवृत्ते वक्त्रे वज्रसंहननः कपिः कायमात्रं च मेधावी ममार्नि च महाकपिः मर्माणि च महाकपिः स तस्या विवृत्ते
वृत्ते वक्त्रे वज्रसंहननः कपिः आयमात्रञ्च मेधावी मर्माणि च महाकपिः स तस्या विकृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानन्निपपात महाकपिः संक्षिप्य मुहुरात्मानं निष्पपाथ महाबलः महाकपिः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः तस्या निमज्जन्तं ददृशुः सिद्धचारणाः संक्षिप्य मुहुरात्मानं निष्पपात महाबलः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः संक्षिप्य मुहुरात्मानन्निपपात महाकपिः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानै यथा चन्द्रं पूर्णं पर्वणि राहुणा ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः ततस्तस्या मर्माण्युत्कृत्य वानरः ततस्तस्या नखैस्तूक्ष्णैर्मर्माण्युत्कृत्य वानरः Grasyamanam. From there, the full line, full verse. Which one? The full verse. Grasyamanam. ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वाणि साहुणा Yatha Chandra. Parvani. यथा चन्द्रपूर्ण ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वाणि Parvani. Not Parvani. Parvani. पर्वणि राहुणा ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तूक्ष्णैर्ममार्ण्युत्कृत्य वानरः ग्रस्यमानै यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तान्तु दिष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः तान्तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य च उत्पपाताथ वेगेन मनः सम्पात विक्रमः तान्तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य च उत्पपाताथ वेगेन मनः सम्पात विक्रमः तान्तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपिप्रवीरो वेगेन ववृधे पुनरात्मवान् स कपिप्रवरो वेगात् ववृधे पुनरात्मवान् Again. स कपिप्रवरो वेगात् ववृधे पुनरात्मवान्
धृतहृत्सा हनुमता पपात विधुराम्भसि. लवणाम्बसि Okay. कृतकृतः हनुमता पपात लवणाम्बसि स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने. स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने स कपिप्रवरो वेगात् ववृथे पुनरात्मवान् कृतकृत्साह हनुमता पपात लवणाम्बसि स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने कपिप्रवीरो वेगेन ववृधे पुनरात्मवान् धृतहृत्सा हनुमता पपात विधुराम्भसि स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकाम्. हतां वानरेणाशु पतितां वीक्ष्य सिंहिकाम् भूतान्याकाशचारीणि तमोचुः प्लवकोत्तमम्. भूतान्याकाशचारिणी तमुचुः प्लवगर्षभः तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकाम् भूतान्याकाशचारिणी तमुचुः प्लवगर्षभम् तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकाम् भूतान्याकाशचारीणि तमोचुः प्लवगोत्तमम् भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतम्. भीममद्य कृतं कर्म महत् सत्वं त्वया हतम् साधयार्थमभिप्रेतमरिष्टं प्लवतां वर. साधयार्थमभिप्रेतमरिष्टं प्लवतां वर भीममद्य कृतं कर्म महत् सत्वं त्वया हतम् साधयार्थमभिप्रेतमरिष्टं प्लवतां वर. Thank you, Gayatri. Thank you very much. भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेतमरिष्टं प्लवतां वर. The second round for two verses, probably each one of you should get. Yeah. Lataji, two verses we'll do together. यस्यत्वेतानि द्वित्वा यस्यत्वेतानि चत्वारि वानरेन्द्र यथा तव. यस्यत्वेतानि चत्वारि वानरेन्द्र यथा तव. धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति. धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति. यस्यत्वेतानि चत्वारि वानरेन्द्र यथा तव. धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति. यस्यत्वेतानि चत्वारि वानरेन्द्र यथा तव. धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति. स तैः सम्पूजितः पूज्यः प्रतिपन्नः प्रयोजनैः. स तैः सम्पूजितः पूज्य प्रतिपन्न प्रयोजनैः. जगामाकाशमाविश्य पन्नगाशनवत् कपिः. जगामाकाशमाविश्य पन्नगाशनवत् कपिः.
सतैः सम्पूजितः पूज्य प्रतिपन्न प्रयोजनैः जगामाकाशमाविश्य पन्नगाशनवत्कपिः। सतैः सम्पूजितः पूज्यः प्रतिपन्न प्रयोजनैः जगामाकाशमाविश्य पन्नगाशनवत्कपिः. Oh, Lalita ji has come. You are okay. Fine. Then remaining verses we'll give it to her. She has just arrived. Okay. प्राप्त भूयिष्ठ पारस्तु सर्वतः परिलोकयन्। प्राप्त भूयिष्ठ पारस्तु सर्वतः परिलोकयन्। योजनानां शतस्यान्ते वनराजीन् ददर्श सः। योजनानां शतस्यान्ते वनराजीन् ददर्श सः। प्राप्त भूयिष्ठ पारस्तु सर्वतः परिलोकयन्। योजनानां शतस्यान्ते वनराजीन् ददर्श सः। प्राप्त भूयिष्ठ पारस्तु सर्वतः परिलोकयन् योजनानां शतस्यान्ते वनराजीन् ददर्श सः। ददर्श च पतन्नेव विविधद्रुमभूषितम्। ददर्श च पतन्नेव विविधद्रुमभूषितम्। द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च। द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च। तदर्श च पतन्नेव विविधद्रुमभूषितम्। द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च। ददर्श च पतन्नेव विविधद्रुमभूषितम्। द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च। सागरं सागरानूपान् सागरानूपजान्द्रुमान्। सागरं सागरानूपान् सागरानूपजान्द्रुमान्। सागरस्य च मुखान्यपि विलोकयत्। सागरस्य च पत्नीनां मुखान्यपि विलोकयत्। सागरं सागरानूपान् सागरानूपजान्द्रुमान्। सागरस्य च पत्नीनां मुखान्यपि विलोकयत्। सागरं सागरानूपान् सागरानूपजान्द्रुमान्। सागरस्य च सागरस्य च पत्नीनां मुखान्यपि विलोकयत्। स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान्। स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान्। निरुन्धन्तमिवाकाशं चकारमतिमान्मतिम्। निरुन्धन्तमिवाकाशं चकारमतिमान्मतिम्। स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान्। निरुन्धन्तमिवाकाशं चकारमतिमान्मतिम्। स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान्। निरुन्धन्तमिवाकाशं चकारमतिमान्मतिम्। कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः। कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः। मयि कौतूहलं कुर्युरिति मेने महामतिः। मयि कौतूहलं कुर्युरिति मेने महामतिः। कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः। मयि कौतूहलं कुर्युरिति मेने महामतिः। कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः। मयि कौतूहलं कुर्युरिति मेने महामतिः। ततः शरीरं संक्षिप्य तन्महीधरसन्निभम्। ततः शरीरं संक्षिप्य तन्महीधरसन्निभम्।
पुनः प्रकृतिमापेदे वीतमोहैवात्मवान् पुनः प्रकृतिमापेदे वीतमोहैवात्मवान् ततः शरीरं संक्षिप्य मन्महीधर सन्निभम् पुनः महीधर did you say मन्मही तन्मही ततः शरीरं संक्षिप्य तन्महीधर सन्निभम् पुनः प्रकृतिमापेदे वीतमोहैवात्मवान् ततः शरीरं संक्षिप्य तन्महीधर सन्निभम् पुनः प्रकृतिमापेदे वीतमोहैवात्मवान् तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलवीर्यहरो हरिः त्रीन् क्रमाणिव विक्रम्य बलिवीर्यहरो हरिः तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारुनानाविधरूपधारी सचारुनानाविविध विस्राम it will not come विस्राम त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः सचारुणानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः सचारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे विचित्रकूटे निपपातकूटे सकेतकोत्तालकनारिकेले सकेतकोद्दालकनारिकेले सकेतकोद्दालकनारिकेले सकेतकोत्तालकनारिकेले महाभ्रकूटप्रतिमो महात्मा महाभ्रकूटप्रतिमो महात्मा ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा. Say the last two lines again. सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष लङ्कां गिरिवर्यमूर्ध्नि समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन् निपपात पर्वते
विधूय रूपं व्यथयन् मृगद्विजान् विधूय रूपं व्यथयन् मृगद्विजान् ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमोध्नि कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन् निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतम् सागरं दानवपन्नगायुतम् बलेन विक्रम्य महोर्मिमालिनम् बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काममरावतीमिव तदर्श लङ्काममरावतीमिव ॐ तत्सत् ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः हरि ओम् तत्सत् सुन्दरकाण्डे प्रथमः सर्गः हरि ओम् तत्सत् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदध्यस्तदा ददर्श लङ्काममराव्यवतीमिव ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः हरि ओम् तत्सत् Thank you, Larita ji. ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काममरावतीमिव ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः हरि ओम् तत्सत् श्री सीतारामचन्द्रार्पणमस्तु. It is Ananta Kripa that Sankalpa is completed, that we could complete the chapter before we go on a little break, which I'm not sure, 2 weeks, 3 weeks, how it will be. But then we have got now enough material to practice. 213 verses, we can keep on repeating. If you can't chant it every day in one go, do 50 verses, which will take about 10-15 minutes every day. And then open the book to read the meaning. Ramayana story, we all know it by heart. But now verse by verse, what does it mean? And sometimes different Ramayana have different versions. So Valmiki has this particular version. This is the Adi Kavya. So to read from the original, what were the actual verses? What was the starting? What is Surasa? Who is Simhika? What he has done? So to read about it in next few weeks. And no need to go ahead. Whatever is done, that itself if we'll redo and see as per the verses or through Valmiki's eyes, not through what we know or what others have said or what Valmiki said. So like that, with that mindset, we have to go into this. Then we have enough material. Then I'll keep you updated when we are soon beginning. Eager to start with the second. Now, since we have done so many verses in day, probably the second sarga will look shorter and sweeter and we might finish it up fast. Once we have done the toughest thing, everything else will look small. 213 verses is not a joke. And with His grace, we could all do it so very easily. If any chanting doubts are coming, do not hesitate to ask me. You can send me a personal message or you can put it in the group for the discussion also. Okay. Any doubts for today's verses? Anybody has anything? Chanting doubts?
So we'll end the session, then we will continue. And in next 2-3 days, if possible tonight, if not, then in next 2-3 days, I'll post a chanting of the full chapter. Ji? Sorry, Varshaji, I have one doubt in verse 166, second line. Dhirgan Jihnam or Dhirga Jihnam? Dirgha. Dirgha Jihvam. Jihvam. So it is not Dhirgan Jihvam, correct? No, no. The vibhakti is for the Dirgha Jivha. Thank you, Varshaji. Any more doubts? That's complete. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vasishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Sita Ramachandrarpanamastu. Hari Om. Hari Om, everyone. Thank you for joining. Thank you. Thank you, Varshaji. Thank you, Varshaji. Hari Om. Thank you. Hari Om. Thank you, Varshaji. Thank you, Sunil.